वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्ति श्री शुभकृतनाम संवत्सरस्य कार्तिक शुक्ल चतुर्दश्याः सोमवासरस्य ददनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य नवंबर सप्तम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचकः अम्बालं पार्थसारथिः, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। ऑस्ट्रेलिया देशस्य मेलबोर्न नगरे संचाल्यमानासु T20 प्रपंच कप क्रिकेट क्रीडा स्पर्धासु भारतस्य क्रीडागणः ह्यः जिम्बाब्वे क्रीडागणेन सह क्रीडित्वा एकसप्तति धावनांकानां आधिक्येन जितवान् आसीत्। देहल्यां सेंट्रल विस्टा नाम्नः नूतन संसद भवनस्य निर्माण कार्याणि वेगेन प्रचलन्ति। प्रायः चतुस्सहस्र कार्मिकाः प्रतिदिनं चतुर्विंशति घण्टाः यावत् कार्यं कुर्वन्ति। केन्द्र सर्वकारः अस्य मासस्यान्ते शीताकाल संसद समावेशान् अस्मिन् भवने एव संचालयितुं संभावयति इति। संस्कृत भारती हरियाणा राज्यस्य सामलखा नगरे ह्यः त्रिदिवसीये अखिल भारतीय गोष्ठीं अखिल भारतीय महिला सम्मेलनं च आरब्धवती। संस्कृत भारत्याः अखिल भारतीयाध्यक्षस्य श्रीमतः गोपबंधु मिश्रा महोदयस्य सारध्ये संचालिते अस्य कार्यक्रमस्य उद्घाटन कार्यक्रमे मुख्य अतिथि रूपेण शिक्षा मंत्री अन्नपूर्णा महोदय अखिल भारतीय महामंत्री श्रीश देवपूजारी महोदयः च भागं गृहीत्वा विविध राज्येभ्यः आगतान् कार्यकर्तॄन् उद्बोधितवन्तौ इति। केरला राज्यस्य जॉनसन नाम कृषकः स्वस्य कृषिक्षेत्रे 43 विधैः व्रीहिधान्यैः कृषिकार्यं करोति। तथैव क्षेत्रे अशोकचक्रवत् व्रीहिसस्यानि उत्पाद्य जनान् आकर्षति। एषः गतवर्षे राज्यस्य उत्तमक्षेत्रीयकृषकः इव पुरस्कारमपि प्राप्तवान् इति। आन्ध्रप्रदेशस्य तेलंगाणायाः च विविधदेवालयानां द्वाराणि चन्द्रग्रहणस्य कारणेन अधिकारिणः श्वः प्रातः 44 AM रात्रौ 20 AM पिधाय संप्रोक्षणानन्तरं द्वाराणि पुनरुद्घाटयिष्यन्ति इति। तेलंगाणायाः मुनुगोडु निर्वाचनस्य फलितांशेषु तेलंगाणा राष्ट्र समितिः ह्यः 10,000 मतदानैः विजयं साधितवती। अस्मिन् अवसरे बीजेपी राज्याध्यक्षः बंडि संजय महोदयः भाषणं कुर्वन् अस्माकं कार्यकर्तारः बहु परिश्रमं कृतवन्तः। धनदानं विना न्यायरूपेण पश्यामः चेत् वयम् एव विजयं साधितवन्तः इत्येवं सूचितवान्। इति वार्ताः। अद्यतनं सुभाषितम्। वित्तात् पुत्रः प्रियं पुत्रात् स्वपिण्डं च तथा प्रियं इन्द्रियाश्च प्रियाः प्राणाः प्राणादात्मा परः प्रियः। भावः। वित्तातपि स्वपुत्रः प्रियः भवति, पुत्रातपि स्वशरीरं प्रियं भवति, स्वशरीरातपि इन्द्रियाणि प्रियाणि भवन्ति, इन्द्रियेभ्यः अपि स्वप्राणाः प्रियाः भवन्ति इति।